पंचांगम उदितुम। प्रीति महोदय। आम महोदय, नमो नमः। अद्यतन संक्षिप्तम पंचांगम। कालयुक्त संवत्सर 2020-20सहस्रतमः वर्षः अस्ति। आश्विन मासस्य कृष्णपक्षः अस्ति। अद्य त्रयोदशी तिथिः अस्ति। मघा नक्षत्रं सिद्धयोगः अस्ति। वैदिक ऋतुः वर्षा ऋतुः, दिक् ऋतुः शरद ऋतुः। ग्रेगोरियन आंग्ल कैलेंडर अनुसारेण सितंबर मासस्य 19 दिनांकः अस्ति। शुक्रवासरः अस्ति। अद्यतन दिनं सर्वेषां कृते शुभं भूयात्। धन्यवादाः। धन्यवादाः महोदयाभ्यः। एतस्यैव अग्रिमक्रमे अनुभवकथनं वक्तुं प्रत्यक्षो गायत्री महोदयम् आकारयामि। गायत्री महोदय। नमो नमः महोदय। सर्वेभ्यः नमस्कारः। मम नाम गायत्री भागवत। अहं महाराष्ट्रराज्यस्य कोल्लापुरनगरे निवसामि। अद्य अहं किञ्चित् अनुभवं साझां करोमि। प्रप्रथमम् अहम् उत्तरप्रदेशसंस्कृतसंस्थानस्य कृते धन्यवादं करोमि। यदा एकवर्षपूर्वम् अहं संस्कृतपठनार्थं संस्थानस्य सम्भाषणकक्षायां प्रवेशं कृतवती, तदा अहं केवलं संस्कृतं पठितुं शक्नोमि स्म। तदर्थं न जानामि, किमपि वक्तुं न शक्नोमि स्म। किन्तु कक्षायां महोदया प्रत्येकस्य प्रश्नानाम् उत्तरं दत्त्वा सम्यक्तया पाठयति। अतः अहम् अधुना संस्कृतभाषायां किञ्चित् सम्भाषणं कर्तुं, गीतानि गातुं च शक्नोमि। अधुना संस्कृतकक्षायां सुभाषितानि, पञ्चाङ्गपठनम् अपि कारयिष्यन्ति। कक्षायां समयः कदा अभवत् एतत् ध्यानेन आगच्छन्ति। अतः अहं संस्कृतपठनेन बहु आनन्दं प्राप्नोमि। उत्तरप्रदेश संस्कृत संस्थानं संस्कृतशिक्षणस्य बहु सम्यक्, समीचीनं, बहु आवश्यककार्यं कुर्वन् अस्ति। एतेन माध्यमेन अस्माकं कृते लाभाः भवन्ति। अस्माकं कर्तव्यम् अस्ति यत् अस्माभिः संस्कृतस्य प्रसाराय कार्यं करणीयम्। सम्प्रति अहम् अधिकाधिकजनान् संस्कृतस्य अध्ययनं कर्तुं वदामि। अन्ते उत्तरप्रदेश संस्कृत संस्थानस्य कृते, मम गुरुवर्याः कृते बहु धन्यवादं प्रणामं करोमि। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः। धन्यवादः महोदयायै। एतस्यैव अग्रिमक्रमे गीतं प्रस्तोतुं मन्त्रिताम् आकारयामि। मन्त्रिते। मन्त्रिता। नमो नमः। सर्वेभ्यो नमो नमः। अहम् एकं संस्कृतगीतं प्रस्तुत करोमि। अवनितलं पुनरवतीर्णास्य, अवनितलं पुनरवतीर्णास्य संस्कृतगङ्गाधारा। धीरभगीरथ वंशोऽस्माकं स्वयं तु कृतनिर्धारा, स्वयं तु कृतनिर्धारा। अवनितलं पुनरवतीर्णा संस्कृतगङ्गाधारा। वीरभगीरथ वंशोऽस्माकं स्वयं तु कृतनिर्धारा, स्वयं तु कृतनिर्धारा। पठतु पण्डितहर्षिरपि, प्रवहतु नित्यमिदं वचसि। निपठतु पण्डितहर्षिरसि, प्रवहतु नित्यमिदं वचसि। प्रविशतु वैयाकरणमुखम्, प्रविशतु वैयाकरणमुखम्। पुनरपि वहता जनमनसि, पुनरपि वहता जनमनसि। पुत्रसहस्रं समुद्रतं स्यात्, पुत्रसहस्रं समुद्रतं स्यात्। यान्ति च जन्म विकाराः। धीरभगीरथ वंशोऽस्माकं
वयं तु कृतनिर्धाराः वयं तु कृतनिर्धाराः अवनितलं पुनरवतीर्णा स्यात् संस्कृतगङ्गाधारा धीर्भगीरथवंशोऽस्माकं वयं तु कृतनिर्धाराः वयं तु कृतनिर्धाराः ग्रामं ग्रामं गच्छामः संस्कृतशिक्षां यच्छामः ग्रामं ग्रामं गच्छामः संस्कृतशिक्षां यच्छामः सर्वेषामपि प्राप्तिहितार्थं स्वक्लेशां नहि गणयेम स्वक्लेशां नहि गणयेम कृते प्रयत्ने किं कृते प्रयत्ने किं एवं सन्ति विचाराः वीरभगीरथवंशोऽस्माकं वयं तु कृतनिर्धाराः वयं तु कृतनिर्धाराः अवनितलं संस्कृतगङ्गाधाराः वीरभगीरथवंशोऽस्माकं वयं तु कृतनिर्धाराः वयं तु कृतनिर्धाराः यावायां संस्कृतिमूला यस्यां व्याप्तिस्तु विशाला या माता संस्कृतिमूला यस्यां व्याप्तिस्तु विशाला वाङ्मयरूपा समभवतु वाङ्मयरूपा सा भवतु लसतु चिरं सा वाङ्माला लसतु चिरं सा वाङ्माला सुरवाणी जनवाणी कर्तुं यदा महे कृतिशूराः वीरभगीरथवंशोऽस्माकं वयं तु कृतनिर्धाराः वयं तु कृतनिर्धाराः अवनितलं पुनरवतीर्णा स्यात् संस्कृतगङ्गाधारा वीरभगीरथवंशोऽस्माकं वयं तु कृतनिर्धाराः वयं तु कृतनिर्धाराः वयं तु कृतनिर्धाराः धन्यवादः नमो नमः जयतु संस्कृतं जयतु नमः भवते धन्यवादः। अग्रिमक्रमे अनुभवं वक्तुं प्रशिक्षु लक्ष्मीटी महोदयाम् आकारयामि। लक्ष्मीटी महोदय। अस्ति वा? अस्तु, अनुभवं वक्तुमेव प्रशिक्षु सुरभिम् आकारयामि। सुरभि। जी। दुग्धेन धेनु कुसुमेन वल्ली शीलेन भार्या कुसुमेन तोयं गुरुं विना भाति न चैव शिष्या शमेन विद्या नगरी जनेन शमेन विद्या नगरी जनेन अस्मिन् सितंबर मासे सर्वानपि विद्या प्रदायकान् अहं बहिः अस्मि महोदय। अस्मिन् सितंबर मासे सर्वान् अपि विद्याप्रदायकान् प्रशिक्षकान् नमस्कारं कृत्वा अस्यां संगोष्ठ्यां सर्वेभ्यः समागतभ्यः विद्वान् जनेभ्यः विदुषीभ्यः अतिथिभ्यः च नमः। सुरभिस्य पाण्ड्यां प्रयागराजवासिनी संस्कृते महती निष्ठा प्रत्यभिज्ञानवदामहम्। अस्मिन् प्रयागराजस्था सुरभिः पाण्डे अहम् उत्तर प्रदेश संस्कृत संस्थानस्य ऑनलाइन प्रशिक्षण योजनायां विगतेभ्यः 3 वर्षेभ्यः पठन्ती अस्मि। संस्थानस्य इयं योजना अबाध गतिना ज्ञानधाराः प्रवाहयति। अनेन माध्यमेन केवलम् उत्तर प्रदेशात् एव न पठन्ति अपितु उत्तर प्रदेशात् अति अभारतात्
विदेशात् अपि पठितवन्तः पठन्ति पठिष्यन्ति च संस्थानस्य कक्षाः प्रातः कालात् 8 देव आरभ्य रात्रौ 9 पर्यन्तं चलन्ति। विविधासु कक्षासु प्रतिमासं निःशुल्करूपेण सहस्राधिकाः प्रशिक्षकाः प्रशिक्षणं प्राप्नुवन्ति। अहं पूर्व संस्कृतेन वदिष्यामि इति तु कदापि न चिन्तितवती, किन्तु अधुना शनैः संस्कृतेन सम्भाषणं कर्तुं समर्था अभवम्। उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथः इत्युक्ते यदि वयं मनसा वाचा कर्मणा च उद्यम परिश्रमं वा करिष्यामः चेत् निश्चयेन स्वकार्येषु सफलाः भविष्यामः। भगवता श्रीकृष्णेनापि श्रीमद्भगवद्गीतायाम् उत्तमम् अस्ति, कर्मणेवाधिकारस्ते मा फलेषु कदाचन इत्युक्ते अस्माकं कर्मणि एव अधिकारः अस्ति न तु फलेषु, अतः कार्यं करणीयमेव इति। एवं भावनया वयं सर्वे कार्यस्मिन् संलग्ना भविष्यामः, तथा च संस्कृत मातु सेवायै संस्कृत साधनायां संलग्ना भविष्यामः, प्रचारं प्रसारं च करिष्यामः इति धिया स्वमनसि विचार्य अहं स्वागिरां विरमामि। जयतु संस्कृतं जयतु भारतम्। धन्यवादः महोदयायै। एतस्य अग्रिमक्रमे प्रशिक्षु वैभवीं श्लोकान् वक्तुम् आह्वयामि। वैभवी। वैभवी अस्ति वा? आम्। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ 17 अर्जुन उवाच ये शास्त्रवितं घोरं तप्यन्ते ये तपोजनाः तेषां निष्ठा तु का कृष्ण सत्त्वमाहोरजस्तमः। श्रीभगवानुवाच त्रिविधा भवतः श्रद्धा देहिनां सा स्वभावजा। त्रिविधा भवतः श्रद्धा देहिनां सा स्वभावजा। सात्विकी रजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयो यः पुरुषो यो यच्छ्रद्धः स एव सः। यजन्ते सात्विका देवा यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनाः। दम्भाहंकार संयुक्ताः कामरागबलान्विताः। योगेशं सच्चिदानन्दं वासुदेवं व्रजप्रियं धर्म संस्थापकं वीरं कृष्णं वन्दे जगद्गुरुं। श्रीकृष्णं वन्दे जगद्गुरुम्। धन्यवादः। साम्प्रतम् अयं कालः समागतः यत्र वयं समागतानाम् अतिथीनां श्रोतुं मार्गदर्शनं च लब्धुं समयं प्राप्तवन्तः। एका उक्तिः स्मर्यते, गुणाः पूजास्थानं गुणेषु न च लिङ्गं न च वयः। तादृशे विदुषे श्री ब्रह्माजी द्विवेदी वर्याय निवेदयामि स्वकीयं वक्तृत्वं प्रस्तौतुं। श्री ब्रह्माजी महोदय। हरि ओम नमो नमः सर्वेभ्यः सर्वाभ्यश्च। गंगातरङ्गरं जटाकलापं गौरी निरन्तरविभूषितवामभागं
नारायण प्रियमनङ्गमदापहारम् वाराणसीपुरपतिं भज विश्वनाथम्। पुनः एक बार सर्वेषां विदुषां स्वागतम् अभिनन्दनम्। अहं चिन्तयामि अस्मिन् अन्तर्जालमाध्यमेन अनेन अन्तर्जालमाध्यमेन सर्वेपि सन्नद्धाः सन्ति, छात्राः एवं च विद्वांसः। अहम् अद्य विद्यालये एव अस्मि। अद्य परीक्षा अपि अस्ति, द्वादश कक्षायाः अर्धवार्षिकी परीक्षा अपि विद्यते। तथापि अत्र किञ्चित् कालः अपेक्षते। इदानीं सर्वप्रथमम् अहं धन्यवादं ज्ञापयामि पूजा महोदयायै यत् या सा मह्यम् आहूतवती। एवञ्च किं नाम अस्ति, श्वेता वरनबाल महोदया, एषा भगिनी अपि मया सह स्मरणम् अस्ति। तत्र किम् अस्ति आसीत् निरालानगरे 18अधिक-द्विसहस्रतमे वर्षे निरालानगरे मया सह कार्यं कृतवती। अहमपि अस्यां योजनायां कार्यं कृतवान् अस्मि। तथा च अस्यां योजनायां येऽपि छात्राः आगच्छन्ति केवलं किमस्ति 15 दिवसेषु एव वार्तालापं कुर्वन्ति संस्कृतेन इति महत् प्रमोदस्थानं। इतोपि मम सौभाग्यमस्ति यत् तदर्थं धन्यवादः। अद्य किमस्ति, अत्र बिहारे आगत्य अत्र विद्यालये पठन पाठनम् आङ्ग्लभाषया भवतु अथवा हिंदी भाषया भवतु, किन्तु संस्कृत भाषायाम् अत्र किमस्ति किमासीत्, अत्र संस्कृत भाषायाः वातावरणं शून्यम् आसीत्, एवं शून्यम् इति कथनीयम्। किन्तु अहम् अत्र आगत्य किञ्चित् प्रयास करणेन मया प्रयासं कृतं यत् अत्र सर्वेपि छात्राः संस्कृतेन किञ्चित् एव किन्तु वदन्ति, पठन्ति च। किमस्ति, एका पङ्क्तिः अस्ति न, अयोग्यः पुरुषः नास्ति योजकस्तत्र सुदुर्लभः, स्थानप्रधानं न बलप्रधानम्। इदानीमेव अस्यां सभायामेव केनापि कथितं यत् ब्रह्माजी महोदयः बहु कार्यं कृतवान् अस्ति संस्कृतगङ्गायाम्। अस्तु, सम्यक् अस्ति, किन्तु तत्र गुरवः सर्वज्ञ महोदयाः ये सन्ति तेषां सन्निधौ एव आगत्य तत्र अहं कार्यं कृतवान् अस्मि। ते किमस्ति, तेषां यदि सन्निधौ कोऽपि गच्छति सोऽपि सर्वं कार्यं कर्तुं समर्थाः भवन्ति, सर्वे एवमस्ति। तर्हि अद्य अस्याः सभायाः अस्मिन् प्रेरणासत्रे विषयः अस्ति संस्कृते किमस्ति, संस्कृते अवसराः, आजीविकानाम् अवसराः। अस्तु, सम्यक् अस्ति। अत्र सर्वेपि अवगच्छन्ति एव संस्कृत विषये। इदानीमेव धीरज महोदयेन कथितं यत् संस्कृत क्षेत्रे बहूनि कार्याणि इदानीमपि सन्ति, यथा पत्राचार माध्यमेन संस्कृत अध्ययनम् अध्यापनम्। इतोपि अवसराः सर्वकारी निजी क्षेत्रेषु च वर्तन्ते। वयं सर्वेपि जानीमः यथा आङ्ग्लभाषायां भवति 30 दिनेषु आङ्ग्लं वदन्तु इति, तथैव संस्कृतमपि अधिकृत्य संस्कृत संस्थान माध्यमेन भवन्तः सर्वेपि पाठयन्ति एव ऑनलाइन माध्यमेन। पाठनेन किं भवति, ये कुत्रापि सन्ति ते सर्वेपि ततः एव ऑनलाइन माध्यमेन संस्कृतम् अवगच्छन्ति, पठितुं शक्नुवन्ति च। एवं विधि एतादृशी विधि तु कोरोना कालतः एव अधिका जायमाना वर्तते, किन्तु एतस्याः योजनायाः बहु लाभं दृश्यते। अस्मिन् विषये अधिकं न वदामि, स्वयमेव जानन्ति एव, किन्तु बहु आनन्दम् आयाति एवं श्रुत्वा यत् संस्कृतमपि अन्तर्जालेन सर्वत्र प्रचार्यते। सर्वत्र प्रचारः संस्कृतस्य अपि भवति। इदानीम् ऑनलाइन माध्यमेन बहवः छात्राः लाभान्विताः भवन्ति, यत्र कुत्रापि सन्ति, विदेशेषु अपि सन्ति, देशेषु
यत्र कुत्रापि सन्ति ततः एव लाभं स्वीकुर्वन्ति। संस्कृत भाषा एका संस्कारी वैश्विक संस्कारस्य यदा आवश्यकता भवति तर्हि सर्वे संस्कृतं प्रति पश्यन्ति। संस्कारस्य भाषा बहु अतीव किम् अस्ति, अतीव सरला मधुरा च संस्कृत भाषा एवं अस्ति यत् संस्कृत विषये ये न अवगच्छन्ति, ये न जानन्ति, ते एव संस्कृतस्य यदा कदा निन्दां कुर्वन्ति। किन्तु येऽपि संस्कृतस्य विषये किमपि अवगच्छन्ति, न्यूनमपि जानन्ति, ते कदापि संस्कृतस्य निन्दां न कुर्वन्ति। अहं यथा पश्यामि यत्र कुत्रापि गच्छामः वयं सर्वत्र संस्कृतज्ञानां सम्मानं भवति एव, सर्वत्र विद्वांसां सम्मानं भवति। किमस्ति यथा श्लोकमस्ति, अत्र इदानीमेव एका बालिका उक्तवती श्लोकं, कियत् सुन्दरं श्लोकं, मया पार्श्वे एव एकः शिक्षकः इदानीम् आगतः, तेन श्रुतं बहु प्रसन्नता व्यक्तः कृतः तेन शिक्षकेन अपि, यत् बहु सुन्दरम् एतादृशी लघु बालिका अपि कथं संस्कृते श्लोकं वदति, शुद्धं शुद्धं वदति, एवं तो वयं सर्वे न वक्तुं शक्नुमः। एतादृशी स्थितिः वर्तते। एवं नास्ति, संस्कृतस्य कृते अहं स्वबिन्दुं प्रति गच्छामि। यथा अस्ति संस्कृतस्य कृते प्रमुख कार्यक्षेत्राणि वदनीयम्। किमस्ति, यथा शिक्षाक्षेत्रं तु अस्ति, अध्यापनं क्षेत्रं, तथैव धर्मगुरु अपि भवति, धर्मशिक्षकः थलसेनायां भवति। इदानीं वयं सर्वे जानीमः सम्पूर्णानन्द इत्यादि सर्वेषु संस्थानेषु पत्रकारिता अपि संस्कृत माध्यमेन भवति, पाठनं, पत्रकारिकायाः पाठनम् अपि भवति। एकं इतोपि अस्ति संस्कृत अनुवादकः, एकः इतोपि भवति संस्कृत अनुवादकः, सर्वत्र एतस्यापि आवश्यकता वर्तते। आयुर्वेद क्षेत्रमस्ति, कर्मकाण्डमस्ति, एवं तु ग्रामीणजनाः अवगच्छन्ति केवलं संस्कृतं तु पूजा पाठस्य एव भाषा अस्ति, किन्तु एवं नास्ति। संस्कृत भाषा संस्कारस्य भाषा, ज्ञानस्य भाषा अस्ति। संस्कृते तु अनेक प्रकार किमस्ति, ज्ञानकोशं वर्तते, सर्वं तु संस्कृते एव अस्ति। यथा वयं जानीमः महाभारतस्य विषये लिखितं वर्तते, विश्वज्ञानकोशं वर्तते, महाभारतमिति विश्वज्ञानकोशः। तथैव अस्माकं मध्ये किमस्ति, चत्वारः वेदाः सन्ति, इतोपि शास्त्राणि, 6 शास्त्राणि सन्ति, 18 पुराणानि सन्ति। वयं जानीमः यत् यदि सप्तकल्पेषु अपि कोऽपि जन्म लभेत् तथापि संस्कृतस्य अन्त नास्ति, इतोपि संस्कृतम् अधिकं वर्तते। वयं सर्वे यथा योगशिक्षकः भवति, संस्कृतस्य एव योगशास्त्रं खलु, योगदर्शनं पठित्वा योगशिक्षकः सम्यक्तया भवितुम् अर्हति। अभिप्रेरकः वक्ता च, अभिप्रेरकः भवितुं शक्नुवन्ति जनाः संस्कृतं पठित्वा। अभिप्रेरकः वक्ता, कोचिंग सेंटर इत्यादिकं, यथा किं कथयामि, संस्कृत गंगा अपि पश्यन्तु एकवारं। संस्कृत गंगा सर्वत्र सम्पूर्ण भारतवर्षे विश्वेपि इदानीं संस्कृतस्य प्रचारं प्रसारं कृत्वा संस्कृत माध्यमेन एव सर्वत्र संस्कृत शिक्षकं प्रेषितवती अस्ति। इदानीमपि सर्वत्र यत्र कुत्रापि पश्यन्तु, यदि संस्कृतस्य शिक्षकः अस्ति तर्हि सः संस्कृत गंगां विषये अवश्यं जानाति, संस्कृत गंगा विषये अवश्यं जानाति इति मम चिन्तनम्। इतोपि अस्ति, यथा समाचार प्रवाचकः भवन्ति, यथा धीरज महोदयेन उक्तं, समाचार क्षेत्रेषु, आयुर्वेदे क्षेत्रेषु, ज्योतिष भवतु, कर्मकाण्डं भवतु, सर्वत्र एव अवसराः सन्ति। संस्कृत विषयम् अधिकृत्य ये छात्राः यत्किमपि पठन्ति, यस्मिन् कस्मिन् क्षेत्रेऽपि गच्छन्ति, तत्र सर्वत्र संस्कृतस्य अवसरः दृश्यते एव। किमस्ति, बहुदिनात् परम् अहम् इदानीं संस्कृत भाषया वदामि अन्तर्जाल माध्यमेन। तदर्थं यत्र कुत्रापि पश्यामि त्रुटि भवति। किं कारणमस्ति? कारणम् एतदेव अस्ति, भाषा भाषणेन आगच्छति, भाषा अभ्यासेन आगच्छति। अनभ्यासे विषं विद्या, अजीर्णे भोजनं विषं, तथैव अस्ति भाषा विषये अपि।
भाषायाः चत्वारि कौशलानि सन्ति। प्रथमं कौशलं श्रवणम् एव भवति। यावत् पर्यन्तं वयं सर्वे श्रवणं कुर्मः तथैव भाषणमपि कर्तुं शक्नुमः। यावत् पर्यन्तं श्रवणं सम्यक् नास्ति तावत् पर्यन्तं भाषणमपि सम्यक् भवितुं नार्हति। तदर्थमेव अत्र किमस्ति, बिहार बोर्ड मध्ये संस्कृतस्य किञ्चित् माहौल किं कथनीयम्, वातावरणं नास्ति, न आसीत्, किन्तु इदानीं सम्यक् अभवत्। इदानीं तु नूतनः शिक्षकः अत्र सर्वत्र नूतनाः शिक्षकाः आगताः सन्ति, तदर्थं किञ्चित् प्रसारः इदानीम् अग्रे सरति। तथैव वदामि तावदेव किमस्ति, यथा आङ्ग्लविद्यालयेषु आङ्ग्लभाषया पठनं पाठनं भवति, भवन्तः सर्वेपि जानन्ति, वयं सर्वे जानीमः यत् आङ्ग्लभाषया एव आङ्ग्लविद्यालयेषु पठनपाठनम् अधिकतरं भवति एव। तदर्थमेव तस्मिन् विद्यालये किमस्ति, सर्वेपि छात्राः प्रायशः आङ्ग्लभाषया वदन्ति। कारणम् एतदेव अस्ति, तत्र अध्ययनम् अध्यापनस्य भाषा एव आङ्ग्लम् अस्ति। तथैव अहं चिन्तयामि, यदा सम्पूर्ण भारतवर्षे गुरुकुले तु भवति एव, यदा विद्यालयाः भवन्ति, सर्वकारी निजी विद्यालयाः वा, सर्वत्रैव संस्कृतभाषा माध्यमेन अध्ययनम् अध्यापनं भवति। तदा एव संस्कृतस्य इतोपि तत्र सर्वत्र प्रचारः प्रसारः भविष्यति इतोपि सम्यक्तया। किमस्ति, पूर्वमेव मया उक्तं यत् भाषा भाषणेन, श्रवणेन, वदनेन, लेखनेन च आगच्छति, अभ्यासेन। अहमेकम् इतोपि वदामि, येऽपि 15 दिवसेषु प्रशिक्षणम् ऑनलाइन स्वीकृतवन्तः, भाषा शिक्षण विषये किमस्ति, अन्तर्जाल माध्यमेन येऽपि छात्राः सन्नद्धि भूत्वा पठितवन्तः, ते सर्वेपि तेषां छात्राणां कृते मम एकः किमस्ति किमस्ति मार्गदर्शनम् इति मत्वा स्वीकुर्वन्तु, यत् अभ्यासम् अवश्यमेव करणीयः, अभ्यासः अवश्यं करणीयः। किमर्थं, यदा भवन्तः 15 दिनानन्तरं पुनः पश्यन्ति यत् त्यजतु, किं पठनीयम्, अवगतं सर्वम् आगतम् एव, किं पठनीयम्, एवं न करणीयम्। किमर्थम्, अस्ति, अहं समयमपि पश्यामि, समयस्य ध्यानं करणीयम् अस्ति न खलु। इतोपि अस्ति, मम पार्श्वे एव अध्यापनक्षेत्रम् अहम् उक्तवान् अस्मि, तदनन्तरं कर्मकाण्डक्षेत्रम्, इतोपि विद्वत् क्षेत्रं भवन्तः जानन्ति, विद्वत् क्षेत्रमपि अस्ति, यथा काशी विद्वत् परिषद् अस्ति, इतोपि ज्योतिष क्षेत्रम् अस्ति, संगीत शास्त्रीय संगीतं भवति खलु, शास्त्रीय संगीतं काश्यां तु इतोपि तत्र चलति, संगीत क्षेत्रम् अस्ति, कथा प्रवचनं भवति संस्कृत भाषया, प्रशासनिक क्षेत्रमपि IAS इत्यत्र सर्वत्र संस्कृतम् अस्ति एव, ग्रन्थलेखनम् अस्ति, यथा सर्वत्र भवन्तः पश्यन्ति, ग्रन्थलेखनमपि संस्कृत भाषया एव भवति, कोचिंग क्षेत्रम् अस्ति एव, व्याख्यान अस्ति, बहवः विद्वांसः व्याख्यान यच्छन्ति, संभाषण क्षेत्रं यथा सर्वेपि इदानीमेव चालयन्ति भगिन्यः ऑनलाइन माध्यमेन संस्कृत संस्थान द्वारा, तथैव इतोपि अवसराः सन्ति। सर्वप्रथमं तु इदानीम् अहम् एवं वदामि यत् संस्कृतं तु किमस्ति, प्रसन्नतायाः भाषा। यदा आनन्दम् इच्छामः तदा संस्कृतं पठनीयम्। संस्कृते इतोपि आनन्दस्य विषयः लघु लघु कथाः सन्ति, यथा पंचतन्त्रे पश्यन्तु, हास्यकणिकाः सन्ति, किमस्ति मार्गदर्शकरूपेण मोटिवेशन् इति भवतु, तत्र हितोपदेशं मध्ये इतोपि अस्ति, किमस्ति चाणक्यनीति मध्ये, नीतिशतकं मध्ये बहवः किमस्ति ज्ञानानि, बहूनि ज्ञानानि सन्ति तत्र संस्कृतभाषायां। तदर्थं संस्कृतभाषा अतीव आवश्यकी वर्तते। एषा योजना, या योजना चलति सा योजना सफली भवति, इतोपि सर्वत्र संस्कृतस्य प्रचारः प्रसारः भवति इति वयं सर्वेपि मन्यामहे। इतोपि
एवं वदामि यथा संस्कृत संस्थानमिति केन्द्रीय संस्कृत विश्वविद्यालयः यस्य परिसरः प्रायशः 14 परिसराः इदानीं सन्ति, सर्वत्र संस्कृतस्य प्रसारः चलति। इतोपि योजना अस्ति केन्द्रीय संस्कृत विश्वविद्यालय माध्यमेन अपि सर्वत्र संस्कृत संभाषण केन्द्राणां स्थापना वर्तते। तेन संस्थानेन सर्वत्र संस्कृतस्य प्रचारः प्रसारः इदानीं प्रचलति। सम्पूर्णेऽपि भारते वर्षे विश्वे अपि ऑनलाइन माध्यमेन एतस्याः योजनायाः सर्वेपि लाभं स्वीकुर्वन्ति और सर्वेषां मुखे लघु लघु वाक्यानां किमस्ति सन्निवेशः वर्तते संस्कृतस्य। तदर्थं सर्वेपि धन्यवादार्हाः। येऽपि संस्कृतं पठन्ति सर्वेपि संस्कृतस्य प्रसारं कुर्वन्तु, सर्वत्र पठन्तु, पाठयन्तु च, लिखन्तु, शुद्धं वाक्यं वदन्तु। किमस्ति लघु लघु वाक्यानां प्रयोगः करणीयः सर्वप्रथमं। लघु लघु वाक्येन किं भवति, त्रुटि न्यूना भवति। यदा वयं शीघ्रतां कुर्मः तदानीमेव किञ्चित् त्रुटि अधिका भवति। तदर्थं वयं सर्वेपि ध्यानं दद्मः यत् लघु लघु वाक्यानां सर्वप्रथमं सरल वाक्यानाम् एव प्रयोगं कुर्मः। नो चेत् तत्र व्याकरणस्य अपि आवश्यकता भवति एव, किन्तु अनया भाषया अनया योजनया इदानीं वयं सर्वे विना व्याकरणं रटनेन एव सर्वेपि छात्राः वयं सर्वेपि संस्कृत सम्यक्तया पठितुं शक्नुवन्तु, वक्तुं शक्नुवन्तु च। एतादृशी योजना यदि सर्वत्र सर्वविध विद्यालयेषु विश्वविद्यालयेषु वा सर्वत्रैव संस्कृतस्य यदा एषा योजना चलति तदा सर्वत्र संस्कृतस्य प्रसारः अवश्यमेव इतोपि वर्धते इति मम विचारः। अस्तु, इदानीं समयः अपि जायमानः वर्तते, अधिकं न वदामि। वयं सर्वे भवन्तः सर्वेपि स्वयमेव विद्वांसः। अस्तु, बहु धन्यवादः पूजा महोदयायै, बहु धन्यवादं ज्ञापयामि श्वेतावरं बाल महोदयैः या भगिनी माम् आहूतवती। तदर्थं सर्वेपि धन्यवादार्हाः येऽपि पठन्ति सन्नद्धाः। अद्य अस्यां संगोष्ठ्यां भवतां सर्वेषां पुनः एकवारम् अभिवादनं, स्वागतम्, अभिनन्दनं च। नमस्कारः। हीयते हि मतिस्तत्र हीनैः सह समागतात् समैश्च समतामिति विशिष्टैश्च विशिष्टताम्। विशिष्टैः उद्बोधनैः वयं कृत्कृत्याः स्वकीय जीवने लब्धावसरे एवमेव मार्गदर्शनं लप्स्यामहे। एतया कामनया इदानीमहम् औपचारिकं धन्यवादं ज्ञापयितुं संस्थानस्य प्रशिक्षक श्री विष्णु पाठक महोदयाय निवेदयामि। श्री विष्णु पाठक महोदय। जी, सर्वेभ्यः नमस्कारः। उत्तरप्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां कक्षाणां माध्यमेन संस्कृते जीविकानाम् अवसराः इत्येतं विषयम् आधृत्य सेप्टेम्बर् मासीयं प्रेरणा सत्रं समायोज्यते। तस्य अंतर्गते आयोजिते कार्यक्रमेऽस्मिन् भवतां सर्वेषां हार्दं स्वागतम्, अभिनन्दनं च। अद्य अस्माकं सौभाग्यं यत् संस्कृतस्य परम विद्वांसः अस्मन् मध्ये समागताः सन्ति। संस्कृत समुपासकेभ्यः श्रीमतेभ्यः ब्रह्माजी द्विवेदी महोदयेभ्यः सर्वेषां पक्षतः हार्दं धन्यवादं विज्ञापयामि। महोदयेन बहु अस्माकं कृते जीवनस्य कृते, अतः तेषु किमपि स्मरणं कारयामि। महोदयेन उक्तं यथा संस्कृतं पठित्वा वयं धर्मगुरु इत्यादि अपि भवितुं शक्नुमः। यथा संस्थानेन सम्पूर्णानन्द आदि माध्यमेन
पत्रिका, साप्ताहिक पत्रिका, वार्षिक पत्रिका अपि आगच्छति। वयं सर्वे तमपि पठित्वा संस्कृत कियत् उत्तमम् आदि भाषा अस्ति वयं ज्ञातुं शक्नुमः। इतोपि संस्कृत भाषा न तो संस्कृत एव यथा आंग्लम् अस्ति आदि विषयाः सन्ति, तो संस्कृते किं, संस्कृते अस्माकं भाषा देववाणी भाषा अस्ति, अतः अस्माकं भाषा अपि अस्ति, अतः विशिष्टा भाषा। इतोपि संस्कृते एव 4 वेदाः, 6 शास्त्राणि, 18 पुराणानि आदि सन्ति। इतोपि महोदयः उक्तवान् अभ्यासः अवश्यं करणीयम्। अभ्यासः करिष्यामि चेत् ज्ञानस्य वर्धनं भवति, भविष्यति। न करणीयः तर्हि इतः स्थापयामः, इतः बहिः गमिष्यति। एवं न करणीयम्। महोदयस्य कृते मनसि एकं श्लोकम् आगच्छति, वक्तुम् इच्छामि। ये विद्यावसुभूषिताः सुकुलजा नीतौ रताः सर्वदा, ये नूनं निज कीर्ति रश्मि विभवैर्दिक्षु प्रकाशंगताः, ते महात्मनां कृतधियां दासी परा दुर्लभा, चेत् विद्या समवाप्यते किम परां, धातां प्रसन्ना स्वयं, धातां प्रसन्ना स्वयं। पुनरेकवारं सर्वेषां पक्षतः महोदयस्य अहं धन्यवादं विज्ञापयामि। सत्रस्य प्रेरणादायकेभ्यः, अस्मत्संरक्षकेभ्यः, मान्यनिदेशकेभ्यः, श्री विनय श्रीवास्तव महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। संस्थानेन संचालितायाः समग्र संभाषण योजनायाः यः पर्यवेक्षकं करोति तस्मै योजना पर्यवेक्षकेभ्यः श्री भगवान सिंह चौहान महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। समग्रं प्रशिक्षणं येषां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षण प्रमुखेभ्यः आदरणीयः सुधीष्टकुमार मिश्र महाभाग